ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీమాత్రే నమః. శుక్లాంబరధరౌ విష్ణుం शुक्लांबरधरौ विष्णुं शुक्लांबरधरौ विष्णुं శశివర్ణం చతుర్భుజం शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं శుక్లాంబరధరౌ విష్ణుం శశివర్ణం చతుర్భుజం शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं ప్రసన్నవదనం ధ్యాయేత్ प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् సర్వవిఘ్నోపశాంతయే. सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये శుక్లాంబరధరౌ విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये శుక్లాంబరధరౌ విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. సరస్వతే నమస్తుభ్యం सरस्वती नमस्तुभ्यं सरस्वती नमस्तुभ्यं వరదే కామరూపిణి वरदे कामरूपिणी वरदे कामरूपिणी సరస్వతే నమస్తుభ్యౌ వరదే కామరూపిణి. सरस्वती नमस्तुभ्यौ वरदे कामरूपिणी सरस्वती नमस्तुभ्यौ वरदे कामरूपिणी విద్యారంభం కరిష్యామి विद्यारम्भं करिष्यामि विद्यारम्भं करिष्यामि సిద్ధిర్భవతు మే సదా. सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा సరస్వతే నమస్తుభ్యో వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. सरस्वती नमस्तुभ्यौ वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यौ वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा సరస్వతే నమస్తుభ్యో వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. గురుబ్రహ్మా గురుర్విష్ణుర్ गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुर्ब्रह्मा गुरुर्विष्णुर् గురుర్దేవో మహేశ్వరః गुरुर्देवो महेश्वरः गुरुर्देवो महेश्वरः గురుబ్రహ్మా గురుర్విష్ణుర్ గురుర్దేవో మహేశ్వరః. गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः గురుః సాక్షాత్ పరబ్రహ్మ गुरुः साक्षात् परब्रह्मा गुरुः साक्षात् परब्रह्मा తస్మై శ్రీ గురవే నమః. तस्मै श्री गुरवे नमः तस्मै श्री गुरवे नमः గురుః సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः
गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां गुरवे सर्वलोकानां गुरवे सर्वलोकानां भिषजे भवरोगिणां भिषजे भवरोगिणां भिषजे भवरोगिणां गुरवे सर्वलोकानां भिषजे भवरोगिणां गुरवे सर्वलोकानां भिषजे भवरोगिणां गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां निधये सर्वविद्यानां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः दक्षिणामूर्तये नमः निधये सर्वविद्यानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां दक्षिणामूर्तये नमः निधये सर्वविद्यानां दक्षिणामूर्तये नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ज्ञानानन्दमयं देवं ज्ञानानन्दमयं देवं ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् निर्मलं स्फटिकाकृतिं निर्मलं स्फटिकाकृतिं ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिं ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानाम् आधारं सर्वविद्यानाम् आधारं सर्वविद्यानाम् हयग्रीवमुपास्महे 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 आधारं सर्वविद्यानां हयग्रीवमुपास्महे आधारं सर्वविद्यानां हयग्रीवमुपास्महे आधारं सर्वविद्यानां हयग्रीवमुपास्महे ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे आदिनाथसमारम्भाम् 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 शङ्कराचार्यमध्यमाम् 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 आदिनाथसमारम्भां शङ्कराचार्यमध्यमाम् आदिनाथसमारम्भाम् शङ्कराचार्यमध्यमाम्
आदिनाथसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् वन्दे गुरुपरम्पराम् वन्दे गुरुपरम्पराम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् आदिनाथसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् आदिनाथसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् आदिनाथसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् आदिनाथसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् अगजाननपद्मार्कम् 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 गजाननमहर्निशम् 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 अगजाननपद्मार्कम् गजाननमहर्निशम् अगजाननपद्मार्कम् गजाननमहर्निशम् अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानाम् अनेकदन्तम् भक्तानाम् अनेकदन्तम् भक्तानाम् एकदन्तमुपास्महे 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 अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानामेकदन्तमुपास्महे अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानामेकदन्तमुपास्महे वक्रतुण्डमहाकाय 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 सूर्यकोटिसमप्रभा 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 वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव निर्विघ्नं कुरु मे देव निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा
वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सत्त्वकार्येषु सर्वदा श्रुतिस्मृतिपुराणानाम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् आलयं करुणालयम् श्रुतिस्मृतिपुराणानामालयं करुणालयम् श्रुतिस्मृतिपुराणानामालयं करुणालयम् नमामि भगवत्पादम् नमामि भगवत्पादम् शङ्करल्लोकशङ्करम् शङ्करल्लोकशङ्करम् नमामि भगवत्पादं शङ्करल्लोकशङ्करम् नमामि भगवत्पादं शङ्करल्लोकशङ्करम् नमामि भगवत्पादं शङ्करल्लोकशङ्करम् श्रुतिस्मृतिपुराणानामालयं करुणालयम् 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 नमामि भगवत्पादं शङ्करल्लोकशङ्करम् अपारकरुणासिन्धुम् अपारकरुणासिन्धुम् ज्ञानदं शान्तरूपिणम् ज्ञानदं शान्तरूपिणम् अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणम् अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणम् अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुम् प्रणमामि मुदावहम् प्रणमामि मुदावहम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदावहम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदावहम् अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणम् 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 श्रीचन्द्रशेखरगुरुं प्रणमामि मुदावहम् यः शिवो नाम रूपाभ्याम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला या देवी सर्वमङ्गला यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला यः शिवो नाम रूपाभ्या या देवी सर्वमङ्गला यः शिवो नाम रूपाभ्या या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसाम् सर्वतो जयमङ्गलम् तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम्
यः शिवो नाम रूपाभ्या या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् यः शिवो नाम रूपाभ्या या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् तदेव लग्नं सुदिनं तदेव तदेव लग्नं सुदिनं तदेव लग्नं सुदिनं ताराबलं चन्द्रबलं तदेव ताराबलं चन्द्रबलं ताराबलं चन्द्रबलं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव तदेव लग्नं सुदिनं ताराबलं चन्द्रबलं तदेव लग्नं सुदिनं ताराबलं चन्द्रबलं विद्याबलं दैव बलं तदेव विद्याबलं दैव बलं बलं लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं विद्याबलं दैव बलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि यत्र योगीश्वरः कृष्णो यत्र योगीश्वरः कृष्णो यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर् तत्र श्रीर्विजयो तत्र श्रीर्विजयो भुवा नेतिर्मतिर्मम ध्रुवा नीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम स्मृते सकलकल्याणम् स्मृते सकलकल्याणम् स्मृते सकलकल्याणम् आजनय्यत्र जायते भाजनै यत्र जायते
भाजनं यत्र जायते स्मृते सकलकल्याणभाजनय्यत्र जायते स्मृते सकलकल्याणभाजनं यत्र जायते स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यम् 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 व्रजामि शरणं हरिम् व्रजामि शरणं हरिम् व्रजामि शरणं हरिम् पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिम् पुरुषस्तमजन्नित्यव्रजामि शरणं हरिम् पुरुषस्तमजन्नित्यव्रजामि शरणं हरिम् स्मृते सकलकल्याणभाजनय्यत्र जायते पुरुषस्तमजन्नित्यो व्रजामि शरणं हरिम् स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यव्रजामि शरणं हरिम् स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यव्रजामि शरणं हरिम् स्मृते सकलकल्याणभाजनय्यत्र जायते पुरुषस्तमजन्नित्यो व्रजामि शरणं हरिम् सर्वदा सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् नास्ति तेषाममङ्गलम् नास्ति तेषाममङ्गलम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् येषां हृदि स्थो भगवान् येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः मङ्गलायतनं हरिः मङ्गलायतनं हरिः येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदि स्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां लाभस्तेषां जयस्तेषां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः कुतस्तेषां पराभवः कुतस्तेषां पराभवः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवर्ष्यामो येषामिन्दीवरश्यामो येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः हृदयस्थो जनार्दनः हृदयस्थो जनार्दनः येषामिन्दीवर्ष्यामो हृदयस्थो जनार्दनः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवर्ष्यामो हृदयस्थो जनार्दनः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः
लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरः श्यामो हृदयस्थो जनार्दनः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवर्ष्यामो हृदयस्थो जनार्दनः श्रीराम राम रामेति श्रीराम राम रामेति श्रीराम राम रामेति रमे रामे मनोरमे रमे रामे मनोरमे रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् सहस्रनाम तत्तुल्यम् सहस्रनाम तत्तुल्यम् राम नाम वरानने राम नाम वरानने राम नाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारम् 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 दातारं सर्वसम्पदाम् दातारं सर्वसम्पदां दातारं सर्वसम्पदाम् आपदामपहर्तारं दातारं सर्वसम्पदाम् आपदामपहर्तारं दातारं सर्वसम्पदाम् आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामम् लोकाभिरामं श्रीरामं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामपहर्तारं दातारं सर्वसम्पदां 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 लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये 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 शिवे सर्वार्थसाधिके शिवे सर्वार्थसाधिके शिवे सर्वार्थसाधिके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी शरण्ये त्र्यम्बके देवी शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते
नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते या देवी सर्वभूतेषु या देवी सर्वभूतेषु या देवी सर्वभूतेषु मातृरूपेण संस्थिता मातृरूपेण संस्थिता मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवीं वाचमजनयन्त देवास्ताम् देवी वाचमजनयन्त देवास्ताम् देवी वाचमजनयन्त देवास्ताम् विश्वरूपाः पशवो वदन्ति विश्वरूपाः पशवो वदन्ति विश्वरूपाः पशवो वदन्ति देवीं वाचमजनयन्त देवास्तौ विश्वरूपाः पशवो वदन्ति देवी वाचमजनयन्त देवास्ताः विश्वरूपाः पशवो वदन्ति देवी वाचमजनयन्त देवास्ताः विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेश मूर्जन्दुहाना सा नो मन्द्रेश मूर्जन्दुहाना सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो धेनुर्वागस्मानुपसुष्टुतैतु धेनुर्वागस्मानुपसुष्टुतैतु सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु देवीं वाचमजनयन्त देवास्तौ विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो देवी वाचमजनयन्त देवास्तव विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु देवी वाचमजनयन्त देवास्तव विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु देवीं वाचमजनयन्त देवास्तौ विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेश मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो देवीं वाचमजनयन्त देवास्तौ विश्वरूपाः पशवो वदन्ति
सानो मन्द्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु ॐ ध्रुवन्ते राजा ॐ ध्रुवन्ते राजा ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः वरुणो ध्रुवन् देवो बृहस्पतिः वरुणो ध्रुवन् देवो बृहस्पतिः ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च ध्रुवन्त इन्द्रश्चाग्निश्च ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् राष्ट्रं धारयतान् ध्रुवम् राष्ट्रं धारयतान् ध्रुवम् ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् आदित्याय च सोमाय आदित्याय च सोमाय आदित्याय च सोमाय मङ्गलाय बुधाय च मङ्गलाय बुधाय च मङ्गलाय बुधाय च आदित्याय च सोमाय मङ्गलाय बुधाय च आदित्याय च सोमाय मङ्गलाय बुधाय च आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च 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 राहवे केतवे नमः राहवे केतवे नमः राहवे केतवे नमः गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 ॐ शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सरस्वते नमस्तुभ्यौ वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे आदिनाथसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् अपारकरुणासिन्धं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदावहम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् पुंसां सर्वतो जयमङ्गलम् तदेव लग्नं सुदिनं तदेव ताराबलं चन्दबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम स्मृते सकलकल्याणभाजनैर्यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवर्ष्यामोदयस्थो जनार्दनः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवीं वाचमजनयन्त देवास्ताौ विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्धुहानाधेनुर्वागस्मानुपसुष्टुतैतु देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्धुहानाधेनुर्वागस्मानुपसुष्टुतैतु देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्धुहानाधेनुर्वागस्मानुपसृष्टुतैतो ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतान् ध्रुवम् आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु।